प्रिय छात्राः, स्वागतं सर्वेषां संस्कृतकक्षायां। संस्कृतव्याकरणे शब्दाः अतीव मुख्याः भवन्ति। अद्य वयं तत् सर्वनामशब्दरूपान् जानीमः। Welcome to online classes, my dear students. Today we are going to learn the grammar point, that is tat sarvanama shabda, in this class. Tat sarvanama shabda. In the previous classes we have learnt etat. Etat is used when the things he, she, it are near to us. If they are far away from us, we use that, this, that, she. Understood? So let us learn tat shabdah pullinge pathamah. तत् शब्दः पुल्लिंगे सह तौ ते तं तौ तान् तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु. पुनरेकवारं पठामः. सह तौ ते तं तौ तान् तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु. सः नाम यः समीपे भवति सः एषः भवति, यः दूरे भवति सः सः इति प्रयुज्यते. एषः रामः, सः भीमः. He is Ram, he is Bhim, one who is away. We use saha. Saha patham patati. एषः तम् आह्वयति. तेन फलं खाद्यते. तस्मै पत्रं ददाति. तस्मात् फलं स्वीकरोति. तस्य गृहं नगरे वर्तते. तस्मिन् उत्तमाः गुणाः सन्ति इति वयं वाक्यानां प्रयोगं कर्तुं शक्नुमः. एतस्य शब्दस्य तत् शब्दस्य पुल्लिङ्गे वयं प्रश्ननिर्माणं पठामः. Let us learn how to make question interrogative sentences. सः फलं खादति. कः फलं खादति? अध्यापकः तम् आह्वयति. अध्यापकः कम् आह्वयति? तेन फलं खाद्यते. केन फलं खाद्यते? प्राचार्यः तस्मै पारितोषिकं ददाति. प्राचार्यः कस्मै पारितोषिकं ददाति? तस्मात् फलं स्वीकरोतु. कस्मात् फलं स्वीकरोतु. तस्य गृहं नगरे वर्तते. कस्य गृहं नगरे वर्तते? तस्मिन् उत्तमाः गुणाः सन्ति. कस्मिन् उत्तमाः गुणाः सन्ति इति पुल्लिङ्गे. सः कः, तं कं, तेन केन, तस्मै कस्मै, तस्मात् कस्मात्, तस्य कस्य, तस्मिन् कस्मिन्. पुनरेकवारं तत् शब्दं वयं पठामः. इदानीं पुनरेकवारं. सः तौ ते तं तौ तान् तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु. पुनः अहं वदामि, द्वितीयवारं भवन्तः वदन्तु. सः तौ ते तं तौ तान् तेन ताभ्यां तैः
तस्मै ताभ्यां तेभ्यः तस्मै ताभ्यां तेभ्यः तस्मात् ताभ्यां तेभ्यः तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु तस्मिन् तयोः तेषु एवम् इदानीं वयं तत् शब्दं स्त्रीलिङ्गे पठामः यथा तत् शब्दः स्त्रीलिङ्गे एवं भवति तत् शब्दः सा ते ताः तां ते ताः तया ताभ्यां ताभिः तस्यै ताभ्यां ताभ्यः तस्याः ताभ्यां ताभ्यः तस्याः तयोः तासां तस्यां तयोः तासु पुनरेकवारं पठामि प्रथमवारम् अहं पठामि द्वितीयवारं भवन्तः माम् अनुपठन्तु सा ते ताः तां ते ताः तां ते ताः तया ताभ्यां ताभिः तया ताभ्यां ताभिः तस्यै ताभ्यां ताभ्यः तस्यै ताभ्यां ताभ्यः तस्याः ताभ्यां ताभ्यः तस्याः ताभ्यां ताभ्यः तस्याः तयोः तासां तस्याः तयोः तासां तस्यां तयोः तासु तस्यां तयोः तासु सा means she they both of them taha all of them tam to her taya by her tasyai to her tasyaha from her tasyaha her tasyam in her like this we have to use it in the sentences. Let us see how to use them. प्रथमा विभक्तिः सा द्वितीया विभक्तिः तां तृतीया विभक्तिः तया चतुर्थी विभक्तिः तस्यै पंचमी विभक्तिः तस्याः षष्ठी विभक्तिः तस्याः सप्तमी विभक्तिः तस्यां. So you see it tasyaha tasyaha is there in panchami vibhakti and shashti vibhakti. You will come to know the meaning by the context. It appears same but they are not same. By context you will understand the meaning. For example, sa gruham gacchati, she goes to home. Mata tam ahvayati, mother calls her. Taya bhojanam paktam, she has cooked the food. Tasyai, mata tasyai bhojanam dadati, mother gives food to her. Tasyaha bhagini tasyaha shatikam swikaroti, sister takes her sari. Tasyaha pita sainikaha asti, her father is a soldier. Tasyam, in her, tasyam uttamaha gunaha santi. And now we will learn how to frame interrogative sentences when these pronouns are there. सर्वनाम शब्दस्य तत् शब्दस्य स्त्रीलिङ्गस्य प्रश्ननिर्माणं कथं करणीयम् इति वयं पश्यामः. सा यदा भवति तदा का, सा गृहं गच्छति, का गृहं गच्छति. माता ताम् आह्वयति, माता काम् आह्वयति. तया भोजनं पक्तं, कया भोजनं पक्तं. तस्यै, पिता तस्यै धनं ददाति, पिता कस्यै धनं ददाति. भगिनी तस्याः शाटिकां स्वीकरोति, भगिनी कस्याः शाटिकां स्वीकरोति. तस्याः पिता सैनिकः, कस्याः पिता सैनिकः. तस्याम् उत्तमाः गुणाः सन्ति, कस्याम् उत्तमाः गुणाः सन्ति. पुनरेकवारं तत् शब्दं वयं
स्पष्टतया पठामः। सा ते ताः, सा ते ताः, तां ते ताः, तां ते ताः, तया ताभ्यां ताभिः, तया ताभ्यां ताभिः, तस्यै ताभ्यां ताभ्यः, तस्याः ताभ्यां ताभ्यः, तस्याः तयोः तासां, तस्याः तयोः तासां, तस्यां तयोः तासु, तस्यां तयोः तासु। यदि एतस्य प्रश्ननिर्माणमस्ति चेत् सा ते ताः काके काः, तां ते ताः कां के काः, तया ताभ्यां ताभिः कया काभ्यां काभिः, तस्यै ताभ्यां ताभ्यः कस्यै काभ्यां काभ्यः, तस्याः ताभ्यां ताभ्यः कस्याः काभ्यां काभ्यः, तस्याः तयोः तासां कस्याः कयोः कासां, तस्यां तयोः तासु कस्यां कयोः कासु इति भवति। एवमेव वयं जानीमः किं शब्दस्य कथम् इति। इदानीं तत् शब्दस्य नपुंसकलिङ्गे शब्दप्रयोगं कुर्मः। तत् भवन्तः जानन्ति एव। तत् ते तानि, तत् ते तानि, तेन ताभ्यां तैः, तस्मै ताभ्यां तेभ्यः, तस्मात् ताभ्यां तेभ्यः, तस्य तयोः तेषां, तस्मिन् तयोः तेषु। तत् शब्दः नपुंसकलिङ्गे यथा पुल्लिङ्गम् इव चलति। केवलं प्रथमा विभक्तिः एवं द्वितीया विभक्तिः एव भिन्नरूपेण रूपाणि भवन्ति। अन्यथा तृतीया विभक्तेः आरभ्य सप्तमी विभक्तिपर्यन्ताः सर्वेपि रूपविशेषाः समानाः एव भवन्ति। यथा तत् ते तानि, तत् ते तानि इति प्रथमा द्वितीया विभक्तिः। अवशिष्टं सर्वं पुल्लिङ्गेऽपि तेन ताभ्यां तैः, नपुंसकलिङ्गेऽपि तेन ताभ्यां तैः, पुल्लिङ्गेऽपि तस्मै ताभ्यां तेभ्यः, नपुंसकलिङ्गेऽपि तस्मै ताभ्यां तेभ्यः, पञ्चमी विभक्तौ पुल्लिङ्गेऽपि तस्मात् ताभ्यां तेभ्यः भवति, नपुंसकलिङ्गेऽपि तस्मात् ताभ्यां तेभ्यः भवति। षष्ठी विभक्तौ तस्य तयोः तेषां, सप्तमी विभक्तौ तस्मिन् तयोः तेषु इति समानरूपाणि सिद्ध्यन्ति। तस्मात् यदि पुल्लिङ्गरूपाणि कण्ठस्थीकृतानि भवन्ति तर्हि नपुंसकलिङ्गरूपाणि अतीव सुलभतया कण्ठस्थीकर्तुं शक्यानि। पुनरपि वयं पुनरेकवारं सम्पूर्णं शब्दं पठामः। प्रथमवारम् अहं पठामि, श्रुत्वा द्वितीयवारं भवन्तः अनुवदन्तु। तत् ते तानि, तत् ते तानि, तत् ते तानि, तत् ते तानि, तेन ताभ्यां तैः, तेन ताभ्यां तैः, तस्मै ताभ्यां तेभ्यः, तस्मै ताभ्यां तेभ्यः, तस्मात् ताभ्यां तेभ्यः, तस्मात् ताभ्यां तेभ्यः, तस्य तयोः तेषां, तस्य तयोः तेषां, तस्मिन् तयोः तेषु, तस्मिन् तयोः तेषु। इदानीम् एतत् तत् शब्दस्य वयं तत् शब्दस्य एकवचनरूपाणि तत्, तत् फलम्, अहं तत् फलं खादितुम् इच्छामि, तेन, तेन एतत् कृतं, तस्मै पारितोषकं ददाति, तस्मात् धनं स्वीकरोति, तस्य गृहं तत्र वर्तते, तस्मिन् फलानि सन्ति इत्यादि रूपेण वयं कर्तुं शक्नुमः। एतस्य शब्दनिर्माणं, शब्दस्य प्रश्ननिर्माणम् एवं कुर्मः। यथा तत् किं, तत् किं, तेन केन, तस्मै कस्मै, तस्मात् कस्मात्, तस्य कस्य, तस्मिन् कस्मिन् एवं सिद्ध्यते।
अद्य वयं तत् शब्दस्य पुल्लिंग स्त्रीलिंग नपुंसकलिंगरूपाणि ज्ञातवन्तः। पुनरेकवारं सम्पूर्णतया तत् शब्दस्य अभ्यासं सम्पादयामः। तत् शब्दः पुल्लिंगे एवं सिद्ध्यति। तत् शब्दः पुल्लिंगे सः तौते तं तौतान् तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु इति सम्पूर्णशब्दः केवलं प्रथमा एतेषाम् एकवचनरूपे एवं सिद्ध्यति। सः तं तेन तस्मै तस्मात् तस्य कस्मिन् एतस्य प्रश्ननिर्माणम् एवं कुर्मः। सः कः, तं कं, तेन केन, तस्मै कस्मै, तस्मात् कस्मात्, तस्य कस्य, तस्मिन् कस्मिन्. So if you replace these pronouns with kim shabda, that will become the interrogative sentence. tat स्त्रीलिंगे एवं रूपाणि भवन्ति। सा ते ताः, तां ते ताः, तया ताभ्यां ताभिः, तस्यै ताभ्यां ताभ्यः, तस्याः ताभ्यां ताभ्यः, तस्याः तयोः तासां, तस्यां तयोः तासु. So in prathama in all the ekavachana रूपाणि एवं भवन्ति। तस्य प्रश्ननिर्माणम् एवं सिद्ध्यति। सा का, तां कां, तया कया, तस्यै कस्यै, तस्याः कस्याः, तस्याः कस्याः, तस्यां कस्याम्. In Napumsakalinga we have next रूपाणि एवं भवन्ति। तत् ते तानि, तत् ते तानि, तेन ताभ्यां तैः, तस्मै ताभ्यां तेभ्यः, तस्मात् ताभ्यां तेभ्यः, तस्य तयोः तेषां, तस्मिन् तयोः तेषु. तत् एकवचने एतानि रूपाणि तत्, तत्, तेन, तस्मै, तस्मात्, तस्य, तस्मिन्. एतस्य प्रश्ननिर्माणम् एवं कर्तुं शक्यते। तत् किं, तत् किं, तेन केन, तस्मै कस्मै, तस्मात् कस्मात्, तस्य कस्य, तस्मिन् कस्मिन्. एवं अस्माभिः अद्य तत् सर्वनाम शब्दः. तत् सर्वनाम शब्द is pronoun used to refer the things which are away. It is he, she, it, but he is the person who is away from us, she is the person who is away from us, it which is away from us, for that we use tat. If something same he, she, it, if it is near to us, we use eshah, esha, etat. एषः पुल्लिंगे, एषा स्त्रीलिंगे, एतत् नपुंसकलिंगे भवति। तदेव तत् शब्दे सः पुल्लिंगे, सा स्त्रीलिंगे, तत् इति नपुंसकलिंगे भवति। पुनरेकवारं ध्यानेन पठन्तु, श्रद्धया पठित्वा मनसि स्थापयन्तु। भवतु शुभदिनं, भवतु अनुदिनं। धन्यवादाः। स्वस्थाः जीवन्तु, गृहे